विषयकः ग्रन्थः संस्कृतभाषायां वर्तते कृषिपराशरः काश्यपीयकृषिसूक्तिः शारङ्गधरसंहिता एते ग्रन्थाः मूलस्रोतः बीजसंरक्षणं जलदानं औषधीनां पोषणं दोषनिर्मूलनं एतेषां विषयाणां विवेचनम् अत्र उपलब्धं भवति वास्तुशास्त्रस्य अथवा स्थापत्यशास्त्रस्य ग्रन्थाः अपि वर्तन्ते मयमतं मानसारः समराङ्गणसूत्रधारः तन्त्रसमुच्चयः शिल्पतत्रम् आदयः ग्रन्थाः सन्ति नागार्जुनस्य रसरत्नाकरः तथा च रसेन्द्रमङ्गलं रसशास्त्रविषयकौ ग्रन्थौ उदाहरणानि बहूनि सन्ति देर् आर् मेनी मोर् एक्साम्पल्स् आफ् द सैण्टिफिक् लिटरेचर् इन् संस्कृत् देर् इस् अ नीड् टु एक्स्प्लोर् देट् अदर्वैस् वि विल् बि जस्ट् कन्फैन्ड् to the literature which is classical literature and only the literature which is called as the spiritual or the dharmika sahityam sanskrut bhasha samshodhane abhinav kshetranam angikaranam eva sanskrut prachara prasarasya sadhanam tadartham kechan bindavah atra aham prastavam प्रथमम् अस्ति बहुविद्याशाखीय अध्ययनं संशोधनं च वि नीड् टु डू मल्टिडिसिप्लिनरि स्टडीस् बहुविद्याशाखीय अध्ययनस्य एतद् युगं संस्कृतस्य अध्ययनार्थं संस्कृतेतरशाखासु अधीताः जनाः आगच्छन्ति तैः निजशाखानां संस्कृतभाषायां किं साहित्यं विद्यते इति अवलोक्य संशोधनं करणीयम् गणितविद् गणितविषयस्य संस्कृतग्रन्थानां गवेषणं कर्तुम् अर्हति सो वी केन् हाव् मेनी एक्साम्पल्स् एक्चुलि देर् केन् बि कोलाबरेशन्स् बिट्वीन् द संस्कृत एक्स्पर्ट् एण्ड् एक्स्पर्ट् आफ् अदर् सब्जेक्ट्स् लैक् फिजिक्स् बायोलजि बोटनि एक्सेट्रा सच् कोलाबरेशन् विल् डेफिनेट्लि हेल्प् टु अण्डर्स्टाण्ड् सैण्टिफिक् लिट्रेचर् इन् टू सेन्स् Then another point is Shastra Charcha Vakyarthah Va Shastra Charcha Vakyarthanam Samayojanam Samskrut Vidvajjaneshu Bhavitum Arhati Tena Chhatreshu Samskruta Sambhashanasya Kaushalya Vikasah Tu Bhavedeva Apitu Vade Vade Jayate Tattva Bodha Iti Jnayena Tattvartha Jnayanam Vada Prativada Samvadaihi Sanjaya Udaharanartham Athato Brahma Jnayasa इति वाक्यं यदि शास्त्रार्थाय दीयते चेत् शास्त्रवाक्यस्य विविधाः पक्षाः वादप्रतिवादरूपेण विद्वज्जनैः प्रतिपादनीयाः तदनन्तरमस्ति भाष्यग्रन्थानां टीकानां वा अध्ययनं संशोधनं च मूलग्रन्थ अध्ययनसदृशं टीकाग्रन्थानाम् अध्ययनं नूतनविचारप्रवाहणा आविष्करणार्थं समुपयुक्तम् टीकाध्ययनेन विषयस्य साङ्गोपाङ्गमध्ययनं भवति अज्ञातविचारप्रवाहाणां ज्ञानं टीकामाध्यमेन भवति टीकाकारस्य भिन्नं मतं तथा च तस्य कारणानि अवगन्तुं टीकाध्ययनम् उपकारकम् फार् एक्साम्पल् वी लर्न् वैदिक लिटरेचर् एण्ड् द अवेलेबल् भाष्य इस् आफ् सायणाचार्य विच् इस् नार्मलि रेट् But there were some other commentators also, like Venkata Madhav, Skanda Swami. So we need to explore those commentaries also to understand different perspectives. Tadanantaram asti aprakashita sahityasya samshodhanam. Samskruta samshodhane atma parikshanam tu karaniyam eva. Charvita charvanam pishta peshanam ma bhave iti dharaniyam. Atah yat na kenapi samshodhitam, na kenapi anakrutam. न केनापि अधीतं तस्य आविष्करणं भवेदिति मन्तव्यम् भाषालेखनचौर्यस्य अनाश्रयः अत्र आवश्यकः प्राथमिकग्रन्थानां सम्यक् अवलोकनम् ईक्षणम् अत्र इष्टम् अन्यथा दुय्यमग्रन्थाधारितसंशोधनं न यथार्थं कदापि इति मनसि सुनिश्चितव्यम् एतानि एवं विधानि सूत्राणि आश्रितव्यानि So these are some points which we can definitely implement to explore Sanskrit because as much as we are confined in Sanskrit literature, Kalidasadikam Sahityam, we cannot attract new generations.
इवन इफ वी स्टडी लिटरेचर ऑफ कालिदास एक्सेट्रा वी नीड टू हैव न्यू विजन न्यू पर्सपेक्टिव टू स्टडी कालिदास एज वेल देन ओनली वी कैन टेक संस्कृत टू न्यूअर जनरेशन्स दैट इज माई अंडरस्टैंडिंग ऑफ कोर्स सो संस्कृत प्रचार प्रसाराय प्रसारार्थम एते बिंदवः आवश्यकः अद्य रक्षाबंधनस्य उत्सवः वयं सर्वे सभाजयामः प्राचीन काले रक्षाबंधनस्य स्वरूपं व्यापकम् आसीत् रक्षासूत्रं सर्वेषां रक्षणार्थम् आसीत् न केवलं भ्रातृभ्यः अतः वयं सर्वे संस्कृतस्य संस्कृतग्रन्थानां भारतीय ज्ञान परंपराणां रक्षणाय बद्धपरिकराः भवेयुः तथा च संस्कृत भाषा अस्माकं रक्षणं करोति इति प्रार्थना कुर्मः जयतु संस्कृतं जयतु भारतं धन्यवादः